गुजरात यात्रायाः द्वितीये दिने अद्यापि प्रधानमन्त्री नरेन्द्र मोदी नैकासां विकासपरियोजनानाम् उपहारं प्रदास्यति। गान्धीनगरे वन्दे भारत एक्सप्रेस रेलयानस्य शुभारम्भं करिष्यति। अहमदाबादे च मेट्रो रेल सेवां समारप्स्यते। तत्रैव अम्बाजीस्थले विभिन्न परियोजनानां शिलान्यासं लोकार्पणं च करिष्यति। राष्ट्रपति पदासीना द्रौपदी मुर्मु अद्य नवदिल्ल्याम् 68तम राष्ट्रिय चलच्चित्र पुरस्कारान् प्रदास्यति। प्रसिद्धा अभिनेत्री आशा पारेखः 20-उत्तर-2000 वर्षाय दादा साहब फाल्के पुरस्कारेण सम्मानयिष्यते। तमिल चलच्चित्राय सोरारै पोटरु सर्वश्रेष्ठ कथा चलच्चित्र पुरस्कारः प्रदास्यते। भारतीय रिजर्व बैंकस्य मौद्रिक नीति समितिः मुम्बई नगरे वृद्धिदरं घोषयिष्यति। भारतीय रिजर्व बैंकेन जून-अगस्त मासयोः रेपो दरे 0.50% मितस्य वृद्धिः कृता आसीत्। यूक्रेन देशस्य 4 क्षेत्राणि अद्य रूसे सम्मिलितानि भविष्यन्ति। रूसस्य राष्ट्रपतिः व्लादिमीर पुतिनः मास्को संसदि स्वीये संबोधने एतत् घोषयिष्यति। रूस संघेन समं सम्मिलितानां क्षेत्राणां नामानि सन्ति लुहान्स्क, डोनेस्क, खेर्सान्, जपोरिजिया इति। राष्ट्रीय खेलेषु अद्य एथलेटिक्स इति क्रीडाकुशलानाम् अथ लक्ष्यभेदकानां मध्ये स्पर्धा। सममेव खड्ग सञ्चालन क्रीडा अथ लॉन बॉल क्रीडा स्पर्धा चापि भविष्यति। अभिवादये, अहमस्मि दीप्ति शर्मा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ वार्ताः। गुजरात यात्रायाः द्वितीये दिवसे प्रधानमन्त्री नरेन्द्र मोदी अद्यापि नैकाः विकासपरियोजनाः प्रारप्स्यति। प्रधानमन्त्री मोदी गान्धीनगर राजधानी इति रेल संस्थात्रात् नूतनं वन्दे भारत रेलयानं हरितपताकां दर्शयित्वा आरप्स्यति। सहैव अहमदाबादे मेट्रो रेल सेवायाः शुभारम्भमपि विधास्यति। गुजरातस्य गान्धीनगरात् केन्द्रीय मुम्बई पर्यन्तं यात्रिभ्यः एका नूतना च सुविधा युज्यते। अस्मिन् रेलयाने यात्रीणां सुरक्षा व्यवस्था प्रबद्धा अस्ति। अहमदाबाद परिवहन सुविधाम् अत्याधुनिकं निर्मातुं मेट्रो परियोजनायाः प्रथम चरणमपि प्रधानमन्त्री उद्घाटयिष्यति। 12,900 कोटि व्ययात्मिका परियोजनायं। तत्रैव कालूपुरे मेट्रो सेवा मुम्बई अहमदाबाद नगरयोः योजिका उच्चगतियुतया रेल प्रणाल्या अपि संयुक्ता भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य अम्बाजी नगरे 270 कोटि मितात्मकानां परियोजनानां शिलान्यासं लोकार्पणं च करिष्यति। प्रधानमन्त्री जनसभामपि सम्बोधयिष्यति। एतासां विकासपरियोजनानां शिलान्यासं वैश्विकस्तरे आधारभूत सुविधासु विकासार्थं, नगरीय यातायात सौविध्य संवर्धनार्थं, बहुविध प्रतिमान संयोजकतायां सौकर्याय प्रधानमन्त्रेः प्रतिबद्धतां दर्शयति। अनेन जनसामान्यस्य जीवनोन्नयनाय प्रशासनस्य प्रतिबद्धता अपि ज्ञायते। प्रधानमन्त्री अम्बाजी नगरे स्थिते प्रसिद्ध देव्याः मन्दिरे दर्शनं पूजार्चनां च करिष्यति। राष्ट्रपति द्रौपदी मुर्मु अद्य नवदिल्ल्याम् 68तमं राष्ट्रिय चलच्चित्र पुरस्कारं प्रदास्यति। भारतीय चलच्चित्रे स्व अतुल्य योगदानाय 20 वर्षस्य दादा साहब फाल्के इति विशिष्ट पुरस्कारं प्रख्यात अभिनेत्र्यै आशा पारेख वर्याय प्रदास्यते। सर्वश्रेष्ठ कथाचित्रस्य पुरस्कारः तमिल भाषीय कथाचित्राय सोरारै पोटरु इत्यस्मै प्रदास्यते। भारतीय अधिकोषस्य मौद्रिक नीति समितिः मुम्बई नगरे अद्य ऋणार्घमानं घोषयिष्यति। मौद्रिक नीति समितेः 3 दिवसीय उपवेशनं बुधवासरात् आरब्धम्।
मौद्रिक नीति समितेः अस्मिन् त्रिदिवसीयोपवेशने महत्वपूर्णाः निर्णयाः सम्भाव्यते। शक्तिकान्त दासस्य आध्यक्ष्ये त्रिदिवसीयोपवेशनं समीक्षितम्। शक्तिकान्त दासः अद्य अस्याः समीक्षायाः निष्कर्षम् उद्घोषयिष्यति। साम्प्रतिक रेपो इति मानं कोविड विभीषकातः प्राक्कालस्य स्तरे 4.5% अस्ति। मई मासात् अधुना यावत् भारतीयाधिकोषेण रेपो मानेषु 14% आधाराङ्कितात्मिकी वृद्धिः विहिता। विश्व बौद्धिक संपदा संघटनस्य वैश्विक नवाचार सूचकाङ्के भारतं 40तमं स्थानं प्राप्तवान् अस्ति। विगत 7 वर्षेषु एषा महती प्रगतिः अस्ति, यदा भारतस्य क्रमाङ्कने 41 स्थानेषु परिष्कारः अभवत्। प्रधानमन्त्री नरेन्द्र मोदी ट्विटर माध्यमेन उक्तवान् यत् सम्पूर्णे भारते नवाचारः अत्यन्तं लोकप्रियतां प्राप्तवान् अस्ति। देशस्य नवप्रवर्तकानां विषये गौरवम् अनुभवन् सः अवदत् यत् भारतं सफलतां प्रति अग्रेसरत् अस्ति, अपि च अस्मिन् दिशि निरन्तरं शिखरं प्रति गच्छति। केन्द्रीय वाणिज्य वस्त्र मन्त्री पीयूष गोयलः ट्वीट माध्यमेन उक्तवान् यत् भारतेन नवाचार क्षेत्रे अपूर्व सफलता प्राप्ता। सः अवदत् यत् एषा प्रगतिः प्रमाणमस्ति यत् भारतं प्रधानमन्त्रिणः मोदिनः नेतृत्वे नवीनतायाः वैश्विक केन्द्ररूपेण उद्भूतमस्ति। स्विट्जरलैंड देशः नवाचार क्षेत्रे विशेषतया पेटेंट सॉफ्टवेयर अनुप्रयोगेषु उच्च प्रौद्योगिकी निर्माण निर्यातेषु च विश्वस्य अग्रत्वं भजते। अस्मिन् सूचकाङ्के अमेरिका देशः 2. स्थानं प्राप्तवान्। तदनन्तरं स्वीडेन, ब्रिटेन, नीदरलैंड च देशाः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी स्वीय 2-दिवसीयायां गुजरात यात्रायां सूरतं सम्प्राप्तवान्, यत्र प्रियनेतारं द्रष्टुं जनेषु अत्यन्तोत्साहः दरीदृष्टः। प्रधानमन्त्रिणा सूरते 34 कोटिरूप्यकाणां विभिन्न परियोजनानां शिलान्यासः लोकार्पणं च कृतम्। प्रधानमन्त्री अस्मिन् अवसरे उक्तं यत् सूरतं श्रमनिष्ठ नगरमस्ति, अत्र प्रतिभायाः सम्मानं भवति। सूरत सही मायने में सेतुओं का शहर है, जो मानवीयता, राष्ट्रीयता और समृद्धि की खाइयों को पाट करके जोड़ने का काम करता है। भाइयों और बहनों, आज जिन प्रोजेक्ट्स का शिलान्यास और लोकार्पण हुआ है, वे सभी सूरत की इस भी पहचान को सशक्त करने वाले हैं। सूरत के कपड़ा और हीरा कारोबार से देश भर के अनेक परिवारों का जीवन चलता है। ड्रीम सिटी प्रोजेक्ट जब पूरा हो जाएगा तो सूरत विश्व के सबसे सुरक्षित और सुविधाजनक डायमंड ट्रेडिंग हब के रूप में विकसित होने वाला है। प्रधानमन्त्री स्वगुजरात यात्रायाः प्रथमे दिवसे ह्यः भावनगरं प्राप्तवान्। तत्र च 6,00,000 कोटि धनराशेः विकासयोजनानाम् उपहारं दत्तवान्। प्रधानमन्त्रिणा गुजरातस्य विकासप्रतिरूपस्य उल्लेखसमये देशस्य कोस्ट् रेखायाः महत्त्वः अपि प्रतिपादितः। प्रधानमन्त्रिणः स्वागते भावनगरे बृहत् संख्यायां जनाः दृष्टाः। ये प्रोजेक्ट भावनगर की पहचान को सशक्त करेंगे, सौराष्ट्र के किसानों को सिंचाई की नई सौगात देंगे, आत्मनिर्भर भारत अभियान को और मजबूती देंगे। रीजनल साइंस सेंटर के बनने से शिक्षा और संस्कृति के शहर के रूप में भावनगर की पहचान और समृद्ध होगी।
दिल्ल्याः तालकटोरा इत्यस्मिन् क्रीडाङ्गणे केन्द्रीय आवास नगरीय कार्यमन्त्रिणा स्वच्छ नगर संवाद कार्यक्रमः प्रारब्धः। दिवसद्वयात्मके कार्यक्रमे प्रदेशानां केन्द्रप्रशासनस्य वरिष्ठाधिकारिणः, सर्वकारेतर संस्थानाम्, अकादम्याः तथा स्वच्छता अभियानस्य जनाः सम्मिलिताः आसन्। कार्यक्रमे केन्द्रीय मन्त्री ट्यूलिप इत्याख्यं प्रशिक्षणं प्रारब्धवान्। अकथयत् च अभियानेन 8 वर्षावधौ लक्ष्यः सम्प्राप्तः। यूक्रेनस्य 4 क्षेत्राणि अद्य रूसदेशे सम्मिलितानि भविष्यन्ति। रूसस्य राष्ट्रपतिः व्लादिमीर पुतिनः मास्को मध्ये संसदि स्वसम्बोधनान्तर्गते यूक्रेनस्थानि 4 क्षेत्राणि रूससङ्घे सम्मिलितानि करिष्यन्ते इत्यस्य उद्घोषणं करिष्यति। स्वीकृतिपत्रे पुतिनस्य हस्ताक्षरसममेव औपचारिकरूपेण यूक्रेनस्य इमानि क्षेत्राणि रूसदेशस्य भागं भविष्यन्ति। एतेषु क्षेत्रेषु लुहान्स्क, डोनेस्क, खेर्सान्, जोपोरिजिया च सम्मिलितानि सन्ति। क्रेम्लिने हस्ताक्षर समारोहानन्तरं पुतिनः भाषणं दास्यति, अपि च यूक्रेनस्थेषु क्षेत्रेषु मास्को द्वारा नियुक्त प्रशासकैः सह मेलनमपि विधास्यति। तत्रैव यूक्रेनस्य राष्ट्रपतिः जेलेन्स्की शुक्रवासरे स्व उच्च रक्षा अधिकारिणां राजनेतॄणां च आपत्सभाम् आह्वास्यति। राष्ट्रिय खेलसु प्रतिभागं स्वीकर्तृभिः क्रीडकैः अद्य विभिन्न स्पर्धासु स्वप्रदर्शनं करिष्यन्ते। अद्य लक्ष्यभेद स्पर्धा भविष्यन्ति। स्पर्धानाम् आरम्भः क्रीडानां विभिन्न स्पर्धानाम् अन्त्यद्वन्द्वरूपेण भविष्यति। एतदनन्तरं लक्ष्यभेद स्पर्धायां पुरुष महिलाः स्वीय अन्त्यचक्रे क्रीडिष्यन्ति। नवदिल्लीस्थ केन्द्रीय संस्कृत विश्वविद्यालये ह्यः प्रमाणवार्तिकम् अथ बौद्धदर्शनम् अन्तरा तुलनात्मकं विमर्शम् आदाय अन्ताराष्ट्रिय संगोष्ठ्याः उद्घाटनम् अभवत्। कुलपतिना प्रोफेसर श्रीनिवास वरखेडी वर्येण उक्तं यत् न्यायशास्त्रद्वयस्य सुदीर्घाः समन्विताः विचारधाराः वस्तुतः भारतीय दर्शनस्य गौरवप्रवर्धकं कालखण्डं विज्ञापयन्ति। ताः एव सुदीर्घाः समन्विताः विचारधाराः साम्प्रतमपि पुनः स्थापनीयाः इति एतस्य कालखण्डस्य विशेषावश्यकता अस्ति। कुलपतेः अनुसारं यावद्वयं स्वपूर्वपक्षं सुदृढं न मन्यामहे तावत् स्वीकीयः उत्तरपक्षः अपि सम्पूर्णतः स्थापितः न भवितुं शक्नोति। विविध विद्यापारङ्गतस्य विशेषतः दर्शन शास्त्र शिरोमणेः वाचस्पति मिश्रस्य विद्वत्तां विशिष्य तदीयां न्यायशास्त्र सम्बद्धां तटस्थता संयुतां किं वा समन्वितां विचार संस्कृतिं प्रशंसता कुलापतिना एतस्मिन् कालखण्डे एतादृशः एव विचारः अस्माभिः सर्वैः इष्टः अस्ति इति सबलं ख्यापितम्। तावदत्र उद्घाटनवसरे अन्येषामपि विदुषां महनीया उपस्थितिः आसीत्, ये न्यायशास्त्रद्वयस्य आधुनिककाले प्रासङ्गिकताम् अनुशीलयितुम् अत्र उपस्थिताः। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।